सत्यं ज्ञानमनन्तं ब्रह्म शिवादिस्तुतं भजद्रूपं गोविन्दं नमचिन्त्यं हेतुम् अदोषं नमस्यामः। सूत्रांशुभिः तमांसि विदस्य वस्तूनि च परीक्षयते सजयति सात्यवतयो हरिः अनुवृत्तो नतप्रेष्ठः। हरये नमः। जन्माद्यस्यतः ओम्। ओम जन्माद्यस्यतः ओम। यतः जन्मादि भवति तद् ब्रह्म इति उक्तम्। यत इति हेतोः, इत इति हेतौ पंचमी भवति। यतः यतः इति वर्तते तत्र गोविन्द तावत्पर्यन्तं सम्पन्नं किल। ब्रह्मलक्षणम् उच्यते इति उक्तं तत्र। अवतरणिका भाष्य टीका भवति तत्र। यो वै भूमा इत्यत्र भूमशब्देन, आत्मा वा इत्यत्र आत्मशब्देन जीवम् अभ्युपेत्य सूत्रकारेण ब्रह्मजिज्ञासा इत्यत्र ब्रह्मशब्देनापि तं जीवमेव आह इति पूर्वपक्षः। भूमादिवाक्यात् प्राक् पत्यादिप्रियता संसूचनया तत्र तत्र जीवस्यैव बोध्यत्वादित्यर्थः। अतः ब्रह्मशब्दस्य जीवे रूढत्वादपि तथा इत्याह बृहदिति। जातिः ब्राह्मणजातिः, शब्दराशिः वेदः, रूढिः योगम् अपहरति इति न्यायात्। तत्र बृहजाति जीव कमलासन शब्दराशिषु इति बृहदातोः अर्थस्तु उक्तः। एवञ्च तत्र रूढिः योगम् अपहरति इति न्यायो वर्तते। एवञ्च बृहत्वात् ब्रह्म इति बृहत्वगुणयोगेन ब्रह्म इति सकलगुणपरिपूर्णत्वं ब्रह्मणः उच्यते। बृहत्वं गुणपूर्णत्वम् इत्यर्थः। गुणपूर्णत्वं कुत्र वर्तते? ब्रह्मणि वर्तते। अर्थात् श्रीकृष्णे विष्णौ वर्तते। एवञ्च बृहत्वात् ब्रह्म इति वक्तुं शक्यते किल इति विचारे प्राप्ते तदानीम् उक्तं योगात् रूढिर्बलीयसी इति। अर्थात् रूढिः योगम् अपहरति इति न्यायः वर्तते। तस्मात् न्यायात् जीवे ब्रह्मशब्दस्य रूढिर्वर्तते। बृहत् ब्रह्म, बृहन्तोऽस्यस्मिन् गुणाः इति ब्रह्म इति गुणपूर्णत्वं ब्रह्मणः भवति इति योगदृष्ट्या ब्रह्मशब्दस्य विष्णुः इत्यर्थकत्वेपि योगात् रूढिर्बलीयसी अथवा रूढिः योगम् अपहरति इति न्यायो वर्तते। अतः अत्र ब्रह्मशब्देन विष्णुः नवाख्यः इति उक्तम्। अनन्तरं पुनः उच्यते इदानीं यतो वा इमानि भूतानि जायन्ति इति उक्तं। तत्र यतः इत्यस्य अर्थः कः? यतः प्रकृति जीवशक्तिकात् ब्रह्मणः हेतोः भूतानि अर्थात् प्राणिनः जायन्ते इत्यर्थः। उत्पद्यन्ते तेन जातानि जीवन्ति इति वर्तते। जातानि तानि येन ब्रह्मणा स्थितिं विदन्ति। एवं यत् प्रयन्ति अभिसंविशन्ति इति वर्तते। प्रयन्ति प्रलय अभिमुखानि तानि यत् प्रविशन्ति इत्यर्थः वर्तते। अतः जीवस्य सकाशादेव एतत् सर्वं सम्भवति इति पूर्वपक्षः क्रियते।
विज्ञानमानन्दं विज्ञानम् इति उक्तम् अस्माभिः। तत्र शरीरे विद्यमानं विज्ञानं जीवरूपं ब्रह्म चेत् वेद प्रकृतितो विवेच्य जानाति तर्हि पाप्मनः हित्वा निरवध्यः सन् सर्वान् कामान् अश्नुते प्राप्नोति कृतकृत्यो भवति इति जीवपरः अर्थः भवति। अर्थात् शरीरे विज्ञानं नाम किं? विज्ञानं नाम जीवः इत्यर्थः। जीवरूपं ब्रह्म चेत् वेद, ब्रह्म चेत् वेद इत्यस्य अर्थः कः इति चेत् जीवरूपं ब्रह्म चेत् वेद, शरीरे जीवः वर्तते, एतादृशं जीवरूपं ब्रह्म चेत् वेद यः जानाति इत्यर्थः। जानाति इत्यस्य शरीरात् अयं जीवः भिन्नः इति यः जानाति इत्यर्थः। ब्रह्म चेत् वेद प्रकृतितः अथवा प्रकृतितः अयं विविक्तः इति यः जानाति तर्हि पाप्मनो हित्वा सर्वाणि पापानि हित्वा निरवध्यः सन् सर्वान् कामान् समश्नुते प्राप्नोति अर्थात् कृतकृत्यो भवति इति श्रुतेः अर्थः। अतः एतत् सर्वं तत्र भाष्यमध्ये एतावदेव उक्तम्। अवतरणिकाभाष्य तद् जिज्ञास्यं ब्रह्म जीवः सर्वेश्वरो वा इति प्रश्नं विधाय विज्ञानं ब्रह्म चेद्वेद तस्मात् चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुते इति तत्रैव जीवेपि ब्रह्मत्व ध्येयत्वादिश्रवणात् ब्रह्मत्वं जीवे श्रुतं, ध्येयत्वं जीवे श्रुतम्। एवञ्च अदृष्टद्वारा भूतोत्पत्त्यादि हेतुत्वसम्भवाच्च अदृष्टेन अर्थात् अदृष्टेन जीवः एव भूतोत्पत्तेः कारणं भवति। यतो वा इमानि भूतानि जायन्ते इति लिखितं समीचीनम्। एतानि पञ्चभूतानि समुत्पद्यन्ते कस्मात्? जीवः एतत् सर्वं स्रष्टुं शक्तो भवति वा इति प्रश्ने जीवे यददृष्टं वर्तते तददृष्टद्वारा जीवः भूतोत्पत्त्यादि हेतुर्भवति। अतः जीवः एव ब्रह्मशब्देन जीवः एव अत्र उच्यते। अतः अतातो ब्रह्मजिज्ञासा इत्यत्र ब्रह्मशब्दस्य जीवः इत्यर्थः जीवस्य जिज्ञासा करणीया इत्येव अर्थः वक्तव्यः इति पूर्वपक्षः। इति प्राप्ते जिज्ञास्यस्य ब्रह्मणः लक्षणमाह। एवं प्राप्ते सति जिज्ञास्य ब्रह्मणः लक्षणम् उक्तं। किमुक्तं? जन्माद्यस्य यतः इति उक्तम् इति अत्र एतावत्पर्यन्तम् अस्माभिरुक्तम्। इदानीम् अत्र यतः इति वर्तते। यच्छब्दात् तसिल् प्रत्यान्तः शब्दः यतः तसिल् प्रत्यान्तम् अव्ययम् यतः इति भवति। अत्र पञ्चमी विभक्तिः श्रूयते किल? यतः यस्मात् इत्यर्थः। यत इति हेतो पञ्चमी, अतः हेत्वर्थे अत्र पञ्चमी वर्तते। एवञ्च अर्थात् अस्य जन्मादि यतः इत्यत्र अस्य विश्वस्य जन्मादि यतः इत्यस्य अर्थः कः? जन्मादीनां प्रति कारणं भवति इति उक्तं स्यात्। एवञ्च तदेव उच्यते तद्गुणसंविज्ञानबहुर्वीहिणा जन्मस्थितिभङ्गादि बोध्यते इति लिखितम्। तद्गुणसंविज्ञानबहुर्वीहिः
अतद्गुणसंविज्ञानबहुर्वीहिः इति बहुर्वीहि मध्ये द्वैविध्यं वर्तते। यः शब्दः तत्र वर्तते तदपि अन्तर्भूय यदि अर्थः उच्यते तर्हि बहुर्वीहिः भवति। अतद्गुणसंविज्ञानबहुव्रीहिः नाम यः शब्दः तत्र श्रुतो वर्तते तादृशशब्दस्य अर्थं विहाय अन्यार्थः यदि स्वीक्रियते तर्हि अतद्गुणसंविज्ञानबहुर्वीहिर्भवति। इदानीं जन्माद्यस्यतः इति उक्तम्। जन्मादि इत्यत्र तद्गुणसंविज्ञानबहुर्वीहिः वा अतद्गुणसंविज्ञानबहुर्वीहिः वा इति तद्गुणसंविज्ञानबहुर्वीहिः स्वीक्रियते तर्हि जन्मादि इति वर्तते। जन्म आदि यस्य तत् जन्मादि इति विग्रहवाक्यं भवति। एवञ्च बहुर्वीहिः एव अत्र तद्गुणसंविज्ञानो वा अतद्गुणसंविज्ञानो वा इति विचारः क्रियते। एवञ्च जन्मादि इत्यत्र जन्मशब्दः अत्र श्रूयते अस्माकम्। एवञ्च जन्म इत्यस्य उत्पत्तिः इत्यर्थः। जन्म इति अन्तर्भाव्य अन्येषां ग्रहणम् अत्र करणीयम् उत जन्म शब्दं विहाय अर्थात् जन्मशब्दस्य यः उत्पत्तिः इत्यर्थः वर्तते तादृश अर्थं विहाय केवलम् अन्यार्थपरो भवति इयं बहुव्रीहिः इति विचारः क्रियते। अतः अत्र उक्तं जन्मादिपद तद्गुणसंविज्ञान बहुर्वीहिः समासेन इदम् अयं शब्दः निष्पन्नः इति उक्तम्। अतः जन्मादि जन्म आदिः यस्य तत् जन्मादि यस्य प्रपञ्चस्य जन्मादि यस्य आदिः जन्म भवति। अर्थात् उत्पत्ति स्थिति लय इत्यादिकं स्वीक्रियते। एवञ्च तत्र जन्म तत्र आदिः भवति। एवञ्च आदि भवति। एवञ्च अत्र जन्माद्यस्य यतः इत्यत्र जन्मादि इत्यत्र जन्म अर्थात् उत्पत्तिः स्थितिः लयः इति एतत् त्रयमपि तत्र स्वीकरणीयम् इत्यर्थः अस्माकम्। तद्गुणसंविज्ञानबहुर्वीहिः आश्रयते चेत् अस्माकम् उपलभ्यते। एवञ्च सूत्रस्य अर्थः कः इदानीम् इति चेत् भाष्ये एव उच्यते। अस्य चतुर्दश भुवनात्मकस्य विरिञ्च्यादिस्थावर अनन्तकर्तृभोक्तृयुक्तस्य नानाविधकर्मफलायतनस्य जीव अतर्क्य अतिविचित्र रचनस्य विश्वस्य इत्यर्थः। अस्य नाम विश्वस्य प्रपञ्चस्य इत्यर्थः। अयं तु प्रपञ्चः कीदृशो भवति इति चेत् एतत् सर्वं विशेषणम्। कीदृशः अयं प्रपञ्चः? चतुर्दश भुवनात्मकः भवति। विरिञ्च्यादि स्थावर अनन्तकर्तृभोक्तृयुक्तः अयं प्रपञ्चः। पलायतनं भवति इदं विश्वम्। जीव अतर्क्य अति विचित्र रचनं भवति इदं विश्वम् इति तस्य एतत् सर्वं विशेषणं भवति। तादृशस्य विश्वस्य यतः नाम हेतो पंचमी इति उक्तम्। अतः यस्मात् परात् वा अविचिन्त्य शक्तिकात् यस्मात् इत्यस्य अर्थः कः इति चेत् परात् इत्यर्थः। परात् सर्वोत्तमात् इत्यर्थः। अथवा अविचिन्त्य शक्तिकात् स्वयं कर्त्रादिरूपात् उपादानरूपात् च इत्यादि यतः शब्दस्य अर्थः।
वाच जन्मादि भवति तद्ब्रह्म अत्र जिज्ञास्यम् इति सूत्रार्थ संपन्नः। अत्र अस्य पुनः गोविन्दभाष्यस्य टीकायां विस्तृतरूपेण अस्य अर्थः प्रकटितो वर्तते। तदपि द्रष्टुं शक्यते अस्माभिः। यतः इति सूत्रे अंतर्गत यच्छब्दः हेत्वर्थे अत्र पंचमी समागता इति अस्माभिरुक्तम्। जन्मादिषु साधारण्यात् भूमादिशब्दात् शब्दान् ब्रह्मणि हरौ व्युत्पादयति भूमात्मा इत्यादिना। तत्र जन्मादिषु साधारण्यात् भूमादिशब्दान् ब्रह्मणि हरौ व्युत्पादयति भूमात्मा इत्यादिना। अर्थात् पूर्वं किमुक्तम् इति इदानीं विचार्यते। जन्माद्यस्येतः इत्यत्र अंतर्गत यच्छब्दस्य हेत्वर्थे पंचमी भवति इति उक्तम्। अनन्तरम् एवञ्च तसिल् प्रत्ययान्तः शब्दः एवञ्च जन्मादिषु साधारण्यात् इति अत्र उक्तम्। अर्थात् भूमा शब्दस्य प्रयोगः कृतः पूर्वं। यो वै भूमा तत्सुखम् इत्यादिकं वर्तते। तत्र भूमा शब्द वाच्यः कः इति चेत् पूर्वमुक्तं भूमा शब्दस्यापि वाच्यः भवति जीवः इति। तन्न इदानीम् उच्यते। एवम् आत्मा इति तमेव आत्मा, तत्र आत्मा शब्द वर्तते। आत्मशब्दस्य अर्थः कः इत्यपि तत्र पूर्वं विचार्य आत्मा इत्यस्य जीवपरत्वं तत्र पूर्वपक्षे काले अस्माभिरुक्तम्। परन्तु इदानीम् उच्यते भूमा इति शब्दस्य आत्मा इति शब्दस्य ब्रह्मशब्द साधारण्यात् इत्यर्थः। अर्थात् जन्मादिषु साधारण्यात्, जन्मादिषु वक्तव्येषु तत्रैव भूमा शब्दस्य प्रयोगो वर्तते, आत्मा इति शब्दस्य प्रयोगो वर्तते। अतः जन्मादि कारणं किं भवति? यः भूमा भवति, यः आत्मा इत्युच्यते, स एव जन्मादिषु कारणं भवति इत्यर्थः। तदुक्तम् अत्र। अतः भाष्यकारः ब्रह्मशब्देन किमुक्तवान्? श्रीहरिः एव ब्रह्मशब्देन उच्यते। तत्र भूमा इति शब्दः आत्मशब्दः वर्तते इत्यादि शब्दानां प्रयोगः केवलं हरौ एव वर्तते, अन्यत्र न इति तत्र उक्त्वा अत्र ब्रह्मशब्दस्य जीवपरत्वं नाङ्गीकरणं न वक्तव्यं, किन्तु ब्रह्मपरत्वम् इति उक्तम्। तदेव अत्र टीकायामपि तदेव उक्तम्। भूमादिशब्दान् ब्रह्मणि हरौ व्युत्पादयति भूमात्मा इत्यादिना। तत्रैव अर्थात् भगवति एव हरौ एव ब्रह्मशब्दः मुख्यवाच्यकः। ततः अन्यत्र अर्थात् भगवतः अन्यत्र अन्यस्मिन् जीवे राजादिशब्दवत् इति राजसेवकोऽपि राजा च उच्यते तद्गुणांश योगात्। राजादिशब्दवत्। एवञ्च ब्रह्मशब्दस्य मुख्यार्थः श्रीहरिः विष्णुः कृष्णः इत्यर्थः। एवञ्च ब्रह्मशब्दस्य प्रयोगः जीवे वर्तते वा न वा इति चेत् वर्तते। यतः राजादिशब्दवत् इति अत्र उच्यते। कदाचित् राजसेवकम् उद्दिश्य
राजशब्दस्य प्रयोगः क्रियते। तत्र तद्गुणांशयोगात्। अतः तद्वत् अत्रापि ब्रह्मशब्दस्य कदाचित् कश्चन गुणः ब्रह्मगतगुणः जीवेपि वर्तते। इदानीं ब्रह्म विष्णुः भवति। विष्णुः सर्वदा नित्यः। एवम् अयं जीवोऽपि नित्यः। एवञ्च नित्यत्वरूप साधारणधर्मवशात् ब्रह्म इति शब्देन जीवोऽपि उच्यते कदाचित्, यथा राजादिशब्दवत् इति उक्तम्। यतः राजशब्दस्य कदाचित् अस्माभिः एवं प्रयोगः क्रियते। सेवकः भवति, सेवकमुद्दिश्य राजानं प्रति गन्तव्यं वर्तते, राज्ञा एतत् कार्यं, राज्ञः समीपे एतत् कार्यम् अस्माकं वर्तते इत्यादिकम् उच्यते। यदि सेवकः राज्ञः अभावं कथयति, इदानीं राज्ञः समीपं गन्तुं न शक्यते इत्यादिकं यदा उच्यते, तर्हि अस्माभिरुच्यते, हे भवानेव राजा, भवानेव एतत् कार्यं करोतु इति सेवकमुद्दिश्यापि राजशब्दस्य प्रयोगः अस्माभिः क्रियते। इदानीं यथा पुरोहितमुद्दिश्य पुरोहितोऽयं राजा संवृत्तः इत्युच्यते अस्माभिः। यतः यथा राज्ञी बहुधनवत्वं वर्तते, तथैव यदि पुरोहितः बहुधनं यदि सम्पादयति तर्हि राजायं पुरोहितोऽयं राजा संवृत्तः इति तत्रापि राजशब्दस्य प्रयोगः यथा क्रियते तद्वदेव अत्रापि ब्रह्मशब्दस्य प्रयोगः जीवेपि ब्रह्मगत कश्चन गुणः अत्रापि वर्तते इति दृष्ट्या ब्रह्मशब्दस्य प्रयोगः जीवे क्रियते। अतः तद्बलात् ब्रह्मशब्दस्य मुख्यार्थः हरिः एव न जीवः। अतः स एव भगवान् एव, स एव भगवान् एव ब्रह्मशब्देन मुख्यरूपेण ब्रह्मशब्देन भगवान् एव उच्यते। अन्यः तदेव उच्यते। अत्र भाष्ये किमुच्यते? अविचिन्त्य शक्तिकात्, अर्थात् भगवती अचिन्त्य शक्तिर्वर्तते। तस्मात् अचिन्त्य शक्तिकात् स्वयं कर्त्रादिरूपात् उपादानरूपाच्च जन्मादि भवति इति उच्यते। तद् ब्रह्म अत्र जिज्ञास्यम् इत्यर्थः। एवञ्च यतः इत्यस्य अर्थः कः? यस्मात् परात् इत्यर्थः। सर्वोत्तमात् अस्य विश्वस्य जन्मादि भवति। तत् ब्रह्म, तत् सर्वोत्तमः विष्णुः एव ब्रह्मशब्दवाच्यः इति अर्थः अत्र। अथवा अविचिन्त्य शक्तिकात् स्वयं कर्त्रादिरूपात् उपादानरूपाच्च जन्मादि यतः इत्यस्य एतत् सर्वम् अर्थः। जन्मादि भवति, तद्ब्रह्म अत्र जिज्ञास्यम् इति सूत्रार्थः सम्पन्नः। अत्र भूमा इति शब्दो वर्तते, आत्मशब्दः जीवे वर्तते इति पूर्वम् उक्तम्। परन्तु भूमात्मशब्दो व्याप्तिगुणयोगेन भगवति मुख्यवृत्तौ भूमादिकरणे वाक्यान्वयादिकरणे च तथैव निर्णिश्यमानत्वात्। भूमा शब्देन कः उच्यते? किं विष्णुरुच्यते उत जीवः? अपि च आत्मशब्देन मुख्यतः वाच्यः कः? किमयं जीवः उत विष्णुः इति ओं
भूमाधिकरणं वर्तते उत्तरत्र ओम भूमा संप्रसादाद्युपदेशात् ओम इति सूत्रं वर्तते। तस्मिन् सूत्रे भूमा इति शब्दस्य मुख्यतया वाच्यत्वं भगवति विष्णौ वर्तते इति सिद्धान्तकृतः उत्तरत्र सिद्धान्तकृतः वर्तते। तत् अस्माभिः ज्ञातव्यं भवति। तदेव उच्यते तथैव निर्णेष्यमाणत्वात्। अतः एवं आत्मशब्दस्यापि वाक्यान्वयम् ओम वाक्यान्वयात् ओम इति सूत्रं वर्तते। तस्मिन्नधिकरणे आत्मशब्दस्यापि मुख्यतया वाच्यत्वं हरौ वर्तते इति अस्माभिः तत्र निर्णेष्यमाणत्वात् ब्रह्मशब्दस्तु निस्सीम अतिशय गुणयोग तत्रैव वर्तते। अतः ब्रह्मशब्दः कुत्र वर्तते इति चेत् भगवति हरौ एव वर्तते। कुतः बृहन्तो ह्यस्मिन् गुणाः ब्रह्म इति ब्रह्मशब्दस्य अर्थः। यतः श्रुतौ एवम् उच्यते अथ कस्मादुच्यते ब्रह्मेति इति श्रुतौ एव एवं प्रश्नः कृतः। बृहन्तो ह्यस्मिन् गुणाः इति ब्रह्म इति उत्तरमपि श्रुतौ उक्तम् अन्यत्र। अतः सकलगुणपरिपूर्णत्वं ब्रह्मणि वर्तते। एवञ्च सकलगुणपरिपूर्णत्वं जीवे नास्ति। अतः गुणपूर्णत्वं ब्रह्मशब्दस्य अर्थः। गुणपूर्णत्वं पुनः साक्षात् वासुदेवे श्रीहरौ विष्णौ एव वर्तते, न पुनः जीवे। अतः ब्रह्मशब्दः मुख्यतया विष्णुपरः भवति। निस्सीम अतिशय गुणयोगात् तत्रैव वर्तते। तदेव उच्यते। मया एतन्न दृष्टम्। अत्र अथर्वशिखायाः तद्वाक्यम् अत्रैव लिखितम्। अथ कस्मादुच्यते ब्रह्मेति बृहन्तोऽस्यस्मिन् गुणाः इति ब्रह्म इति श्रौतनिर्वचनम् एव वर्तते। अतः अयं तत्रैव मुख्यः। अतः ब्रह्मशब्दोऽपि विष्णौ एव मुख्यः। ततो अन्यत्र च तद्गुणांशयोगात् भक्त एव इति वर्तते। भक्त इति न भाक्तः इति तत्र समीकरणम् आवश्यकम्। तद्गुणांशयोगात् ब्रह्मगत कश्चन गुणः जीवेऽपि वर्तते इति दृष्ट्या जीवेऽपि ब्रह्मशब्दप्रयोगः कृतः। न कृतः इति न वदामः, कृतो वर्तते क्वचित्। तत् कुतः इति चेत् ब्रह्मणि नित्यत्वं वर्तते, तच्च नित्यत्वं जीवेऽपि वर्तते। चेतनत्वं ब्रह्मणि वर्तते, चेतनत्वं जीवेऽपि वर्तते, चैतन्यं वर्तते। अतः किंचित् गुणयोगात् ब्रह्मशब्दस्य प्रयोगः जीवेऽपि वर्तते, परन्तु भाक्त एव राजादिवत् इति उक्तम्। भाक्तः भाक्तः नाम भक्तिजन्यविषयः। भक्तिर्नाम का? भक्तिः नाम लक्षणावृत्तिः इत्यर्थः। भक्तिर्नाम भगवद्भक्तिः इति यथा उच्यते सा भक्तिर्न। भक्त्या बोधितः अर्थः भाक्तः। भक्तिर्नाम लक्षणावृत्तिः एवञ्च लक्ष्यार्थः इत्यर्थः। भाक्त एव औपचारिकः। भाक्त एव राजादिवत् सेवकम् उद्दिश्य अयमेव राजा इति कदाचित् अस्माभिरुच्यते। तत्र राजशब्दस्य प्रयोगः मुख्यवृत्त्या न लक्षणया तत्र अर्थात् औपचारिकप्रयोगः इत्येव ज्ञातव्यम्। तद्वत् ब्रह्मशब्दस्य प्रयोगोऽपि जीवे औपचारिकः। स एव स्वाश्रितत्वात् सत्यनीश्वर सत्य नीरदिः तापत्रय विप्लुष्यमानैः जीवैः निःश्रेयसाय जिज्ञास्यः। अतः परब्रह्माविदानः पुरुषोत्तम एव जिज्ञासा कर्मभूतः। अतः अथातो ब्रह्मजिज्ञासा इत्यत्र जिज्ञासायाः कर्मभूतः कः?
जीवः उत विष्णुः इति विचारे जिज्ञासा कर्मभूतः परब्रह्माभिधानः पुरुषोत्तमः श्रीकृष्णः विष्णुः हरिः एव इत्यर्थः। कुतः इति चेत् स एव स्वाश्रित तत्र किमपि वर्तते एवं स्वाश्रित एवं तत् वात्सल्य इति भवेत्। तत् स्वाश्रित वात्सल्य नीरदिः इति वर्तते। अर्थात् स्वाश्रितानां जीवानां वात्सल्य विषये नीरदिः समुद्रः अर्थात् करुणासमुद्रः इत्यर्थः। एवञ्च स्वाश्रितानां जीवानाम् उपरि अयं भगवान् वात्सल्यवारिधिः अर्थात् करुणासमुद्रः वात्सल्यसमुद्रः। अपि च तापत्रय विप्लुष्यमानैः जीवैः निःश्रेयसाय जिज्ञास्यः। कीदृशः सः विष्णुः? जिज्ञास्यो भवति। कैः जीवैः? कथं भूतैः जीवैः? विप्लुष्यमानैः जीवैः। केन? तापत्रयेण। तापत्रयेण दुःखम् अनुभवद्भिः जीवैः निःश्रेयसाय जिज्ञास्यो भवति अयं विष्णुः। अतः परब्रह्माभिधानः पुरुषोत्तमः एव अत्र जिज्ञासा कर्मभूतः इति भाष्यवाक्यम् अत्र वर्तते। एतत् सर्वम् एवञ्च भगवत्शब्दवाच्यं वाच्यः भवति तत्र विष्णुः एव। विप्लुष्यमानैः इत्यस्य अर्थः कः इति चेत् दह्यमानैः। विप्लोषणं विप्लोषणं नाम दहनं दह्यमानं दह्यमानैः इत्यर्थः। अतः संसारे दह्यमानैः निःश्रेयसाय अर्थात् मोक्षाय इत्यर्थः। एतत् सर्वम् उक्तम्। अनन्तरं किमुच्यते? अतः परब्रह्माभिधान पुरुषोत्तम एव जिज्ञासा कर्मभूतः। न च अत्र गुणाध्या तत्रापि कश्चन क्लेशः वर्तते। गुणाध्यासो इति भवेत्। तत्र गुणाध्यासो वक्तुं युक्तः। न चात्र गुणाध्यासो वक्तुं युक्तः वस्तुतः ब्रह्मत्वप्रसङ्गात् एतदुच्यते। अत्र न चात्र गुणाध्यासो युक्तः। अत्र अत्र इत्यत्र कुत्र? ब्रह्मणि। अत्र ब्रह्मणि गुणाध्यासो न युक्तः इति उच्यते। अर्थात् यद्यपि ब्रह्मणि गुणाः एव न सन्ति, सः निर्गुणो वर्तते इति अद्वैतिनां वादः भवति। अतः सः निराकारः निर्धर्मकः निर्गुणः इति ब्रह्मा इति वदन्ति ते। अतः किं गुणाः न सन्त्येव? एवञ्चेत् बृहन्तोऽस्यस्मिन् गुणाः इति ब्रह्मा इति उक्तं किल इति चेत् नैव। वस्तुतः ब्रह्मणि गुणाः न सन्ति। गुणानां केवलम् अध्यासः आरोपः एव वर्तते इति अद्वैतिनां वादो वर्तते। तद्वत् अस्माभिः किमुच्यते वा इति प्रश्ने न चात्र गुणाध्यासो वक्तुं युक्तः। अत्र विष्णौ श्रीहरौ तत्र गुणानाम् आरोपः न क्रियते। वस्तुतः गुणानाम् अधिकरणं भवति। गुणस्वरूपं भवति अयं विष्णुः। वस्तुतो ब्रह्मत्वप्रसङ्गात् तदेव उच्यते। अतः अत्र वस्तुतः इति अर्थात् बृहद्गुणयोगेन ब्रह्मत्वं श्रुत्या वर्णितम्। यद्यपि रूढिः योगात् बलवती। पूर्वम् अयं प्रश्नः कृतः,
अयं सन्देहः प्रकटितः। बृहन्तो ह्यस्मिन् गुणाः ब्रह्म इति बहुगुण अनन्तगुणयोगत्वेन ब्रह्मशब्दस्य विष्णुपरत्वाङ्गीकारे स तु योगेन भवति। एवञ्च गुणाश्रयत्वं ब्रह्मणः इति यदुक्तं तत् योगेन, परन्तु जीवे ब्रह्मशब्दस्य रूढिर्वर्तते, अतः रूढिः योगापहारिणी इति उक्तम् अस्माभिः। एवञ्च योगात् रूढिर्बलीयसी इत्यपि अयमेव न्यायः। तस्मान्न्यायात् योगेन विष्णुपरत्वं यदि ब्रह्मशब्दस्य उच्यते, परन्तु रूढिर्वर्तते ब्रह्मशब्दस्य जीवे, अतः रूढेः प्राबल्यात् योगार्थः नैव स्वीकरणीयः इति पूर्वम् उक्तम्। तदेव इदानीम् उच्यते। श्रुत्या वर्णितं यद्यपि रूढिर्योगात् बलवती, तथापि श्रुत्युक्तस्य योगार्थस्य जीवे असंभवात् न सा आद्रियते। परन्तु यश्च योगः श्रुत्या एव प्रतिपादितः, तस्य अर्थः कः? इदानीं श्रुत्यर्थं कथं जीवे वक्तुं शक्यते? इदानीं श्रुत्यर्थः कुत्र भासते? एवं चेत् श्रुतेः कश्चन अर्थः अस्माभिर्वर्णनीयः। ब्रह्मशब्दार्थः यदि जीवो भवति तर्हि अथ कस्मादुच्यते ब्रह्मेति? बृहन्तो ह्यस्मिन् गुणाः इति ब्रह्म इति श्रुतौ एव योगः प्रदर्शितः। यदि ब्रह्मशब्दार्थजीवो भवति तर्हि जीवे अस्याः श्रुतेः समन्वयः कथम् इति प्रश्नः अवतरति। तस्य उत्तरं किं वक्तुं शक्यते? तदेव उच्यते, योगार्थस्य जीवे असम्भवात्। एवञ्च ब्रह्मशब्दस्य जीवः इत्यर्थः यद्यङ्गीक्रियते तर्हि योगार्थस्य समन्वयम् एव कर्तुं न शक्यते। अतः जीवः इत्यर्थः न स्वीकरणीयः। अपि च रूढिः योगापहारिणी इत्यपि न स्वीक्रियते, न आद्रियते। ज्ञानञ्च इति परोक्षं शब्दः इति उक्तम्। तत्र अत्र उच्यते वस्तुतः ब्रह्मत्वप्रसङ्गात् जिज्ञासा च ज्ञानेच्छैव ज्ञानञ्च परोक्षापरोक्षरूपं द्विधम् विज्ञाय प्रज्ञां कुर्वीत इति श्रुतेः। तत्र परमेव प्रापकं पूर्वं तु तत्र द्वारम् इति स्फुटी भविष्यति। एतदुच्यते। इदानीं जिज्ञासा कर्मभूतः कः? विष्णुः इति उक्तम्। अनन्तरं जिज्ञासा कर्तव्या इत्युक्तं। जिज्ञासा इत्यत्र अर्थः कः? जिज्ञासा च ज्ञानेच्छैव। ज्ञानसम्पादनार्थं या ज्ञातुम् इच्छा जिज्ञासा, एवञ्च ज्ञानेच्छैव जिज्ञासा भवति। ज्ञानं नाम कीदृशं ज्ञानं प्राप्तुम् अस्माकम् इच्छा इति प्रश्ने ज्ञानं द्विविधं भवति, परोक्षज्ञानम् अपरोक्षज्ञानम् इति। यतः भगवद्विषये परोक्षज्ञानम् अपरोक्षज्ञानम् उभयमपि आवश्यकम् इत्युच्यते। विज्ञाय प्रज्ञां कुर्वीत इति वर्तते। विज्ञाय प्रज्ञां कुर्वीत इत्यस्य अर्थः कः? एवञ्च विज्ञाय प्रज्ञां कुर्वीत इति चेत् अत्र तस्य उत्तरम् अत्र व्याख्याने एतत् लिखितं वर्तते। ज्ञानञ्च इति परोक्षं शब्दः, अपरोक्षं तु भक्त्युपासन शब्दव्यपदेश्यः अनुभवः। तत्र प्रमाणं विज्ञाय प्रज्ञां कुर्वीत इति। विज्ञाय इत्यस्य अर्थः कः? ज्ञात्वा इति उच्यते। अर्थात् वेदात् विदित्वा इत्यर्थः।
वेदस्य अध्ययनं करणीयं वेदाध्ययनेन अस्माकं ज्ञानम् उपलभ्यते तज्ज्ञानं कीदृशं भवति शाब्दबोधात्मकं तज्ज्ञानम् यतः वेदो नाम कः शब्दराशिः एवञ्च शब्देभ्यः जायमानं ज्ञानं शाब्दबोधः भवति अतः वेदात् विदित्वा अर्थात् परोक्षज्ञानं वेदात् अस्माकं भवति अनन्तरं प्रज्ञां कुर्वीत इति वर्तते प्रज्ञां नाम उपासनां कुर्वीत इत्यर्थः भवति अत्र शब्दः इति मास्तु परोक्षं शब्दः इति न शाब्दः इति तत्र समीकरणं करणीयं पुस्तके ज्ञानञ्च इति परोक्षं शाब्दः शब्दः न शाब्दः शब्देन जायमानं ज्ञानं परोक्षज्ञानम् इति उच्यते अपरोक्षं तु भक्त्युपासना शब्दव्यपदेश्यः अनुभवः भक्तिः इत्युच्यते उपासना इति उच्यते एतादृश भक्ति उपासनादि शब्दव्यपदेश्यः यः अनुभवः भवति तदेव सः अनुभवः एव प्रज्ञा इत्युच्यते विज्ञाय प्रज्ञां कुर्वीत इत्यर्थः तत्र प्रमाणं विज्ञाय इति विज्ञाय वेदात् विदित्वा प्रज्ञाम् उपासनां कुरु इत्यर्थः एवञ्च परं विज्ञानं पूर्वं ज्ञानं तदुच्यते अत्र एवञ्च तत्र परमेव प्रापकं पूर्वं तु तत्र द्वारम् इति स्फुटीभविष्यति इति भाष्ये उक्तं तत्र परमेव प्रापकम् एवञ्च अपरो अनुभवः एव अपरोक्षज्ञानमेव आवश्यकं भवति पूर्वं द्वारं भवति अर्थात् परोक्षज्ञानं वेदस्य अध्ययनानन्तरं श्रुतीनाम् अर्थज्ञानं यज्जायते तत् पुनः परोक्षज्ञानं भवति तत् द्वारं भवति अनेन द्वारेण अपरोक्षज्ञानम् अस्माकम् उत्पद्यते भक्तिः इत्युच्यते अपरोक्षज्ञानम् इत्युच्यते तत् पुनः तत् प्रापकं भवति तदेव उक्तं पूर्वं ज्ञानं तत्र विज्ञाने इह उपयोगी इति तत्सर्वं प्रतिपादितं तत्र भाष्ये यदुक्तं तस्य विवृतिरपि तत्र दत्ता वर्तते एवञ्च ज्ञानञ्च परोक्षापरोक्षरूपं द्विविधं विज्ञाय प्रज्ञां कुर्वीत इति श्रुतेः तत्र परमेव प्रापकं पूर्वं तु तत्र द्वारम् इति स्फुटीभविष्यति कुत्र स्फुटीभविष्यति एतत् सर्वम् इति चेत् साधनाध्यायः इति तृतीयाध्यायः वर्तते तत्र साधनाध्याये अपरोक्षज्ञानं प्रति साधनं किम् इति विचार्यमाणे एतत् सर्वं तत्र स्फुटीभविष्यति विज्ञानं ब्रह्म च इत्यादिकं विज्ञानं ब्रह्म चेद्वेदा इति तैत्तरीयश्रुतौ उक्तं तत्र जीवस्वरूप ज्ञानम् इह उपयोगी इति इहैव वक्ष्यते च एतदुक्तम् पुनः आगामिन्यां कक्षायाम् एतत् सर्वं विचारयामः इदानीं घण्टा 20:09 अभूत् अतः पुनः आगामि विचारं कुर्मः हरये नमः